अथ गंगातीरनिवासि श्रीनारायणाचार्यविरचितं श्रीवादिराजकवचं भ्राजल्ललाटे लसदूर्ध्वपुण्ड्रं स्वङ्गाररेखाङ्कितमध्यदेशम् आकण्ठमानाभिसुलम्बमानां मालां तुलस्य क्षमयीं दधानम् श्रीमुद्रया चिह्नितसर्वगात्रं करोल्लसच्छ्रीजपमालिकं परं हृत्पुण्डरीकस्थशुभाम्बरस्थं श्रीवाजिवक्त्रं सततं स्मरन्तम् जितारिषड्वर्गहृताघराशिं कूर्मासनस्थं सुतपः प्रभावम् श्रीमद्धयग्रीवदयैकपात्रं शमादिसम्पत्तियुतं विरागिणं सच्छास्त्रनिष्ठं भुवि राजमानं वादीभसिंहं सुमतप्रतिष्ठितम् एवं मुनीन्द्रं कविवादिराजं ध्यात्वा तदीयं कवचं पठेत्सुधीः सदावधूतशेखरं खरारिपादमाश्रितं श्रितार्तिहारिणं द्रुतं गुरुं हृदि स्थितं भजे गुरुमखिलगुणग्नं सद्गुणैकाधिवासं शमदमपरिनिष्ठं सत्त्वनिष्ठं वरिष्ठं सकलसुजनशिष्टं नित्यनिर्धूतकष्टं हयमुखपदनिष्ठं मां भजन्तु प्रपन्नाः वादिराजः शिरः पातु भक्तत्राणकृतोद्भवः वादिराजः पातु फालं जगद्वन्द्यपदाम्बुजः वादिराजः पातु नेत्रे दृष्टभूतीर्थसागरः वादिराजः श्रुती पातु श्रुत्यर्थकृतचारुधीः वादिराजः पातु नासां प्राणायामपरायणः वादिराजः पातु वक्त्रं हयग्रीवस्तुतिप्रियः वादिराजोधरं पातु मधुरीकृतनिस्वनः वादिराजः पातु कण्ठं चित्रसङ्गीतसुस्वनः वादिराजः पातु भुजौ तप्तायुधलसद्भुजः वादिराजः पातु करौ वाजिवक्त्राङ्घ्रिपूजकः वादिराजः पातु चित्तं पूर्णविद्याहृदम्बुजः वादिराजः पातु नाभिं पद्मनाभस्तुतिप्रियः वादिराजः पातु कटिं दिव्यसूत्रलसत्कटिः वादिराजः पातु चोरू मोचायुगसमप्रभः वादिराजः पातु जङ्घे हयानननतिप्रियः वादिराजः पातु पादौ कृतभूसत्प्रदक्षिणः तपोमयतनुः श्रीमान् पातु मे सर्वतस्तनुं वादीन्द्रः पूर्वतः पातु दिव्यदण्डस्तु दक्षिणे योगीन्द्रः पश्चिमे पातु वामे कविकुलाग्रणीः आग्नेयां भूसुरः पातु नैऋत्यां मङ्गलप्रदः हनूमत्किङ्करः पातु वायव्यां भक्तवत्सलः ईशान्यां पातु शुभदः सर्वाशुभनिवर्तकः वादिराजः पातु चोर्ध्वमूर्ध्वरेतोऽग्रणीः सदा वादिराजस्त्वधः पातु तमोद्वारनिवर्तकः ॐ नमो वादिराजाय दीर्घदारिद्र्यघातिने राजभोगप्रदात्रे च नमोऽस्तु जयदायिने श्रीं नमो वादिराजाय दीर्घदारिद्र्यघातिने
राजभोगप्रदात्रे च नमोऽस्तु जयदायिने मूकमाविश्य मां साक्षाद्वादिराजगुरूदितं यजेतत्पठते भक्त्या बन्धपाशाद्विमुच्यते श्रीवादिराजकवचादसुता ससुता भवेत् नारी नरोऽथ शूद्रो वा सर्वदेदं पठेद्यदि धर्मार्थकाममोक्षादीन् लभते नात्र संशयः श्रीवादिराजकवचं भक्तियुक्तः पठेद्ध्रुवं मनसा चिन्तितं ह्यर्थं प्राप्नोति सुखसन्ततिं भवेत् सर्वत्र विजयी विद्वान् दुर्वादिसैन्यतः सर्पवृश्चिकसम्भूत विषविद्रावकारणं मूको ह्यमूकतां याति मूर्खो विद्वत्त्वमाप्नुयात् कुष्ठीशिष्टत्वमाप्नोति रोगी रोगवियोगवान् कवचस्यास्य पठनाद् भक्तियुक्तेन चेतसा यजेतत्कवचं विद्वान् लिखित्वा पूजयेत्यदि भूर्जे वा तालपत्रे वा सर्वसिद्धिमवाप्नुयात् गङ्गातीरनिवासिना कृतमिदं नारायणाख्यायुजा दिव्यं सद्वरवादिराजकवचं तत्सर्वदा यः पठेत् सद्भक्त्या सततं सुशास्त्रसुरतिं भक्तिं रमेशे निशं मुक्तिं चापि परत्र भुक्तिमिह सद्विद्यां यशः प्राप्नुयात् विमलसकलगात्रं शुद्धकैवल्यपात्रं शुभगुणगणसान्द्रं भूमिभूषामणीन्द्रं विदितसकलशास्त्रं साधुचित्तं यतीन्द्रं तुरगवदनभाजं नौमि सद्वादिराजं मायीभवैरिणे माध्वराद्धान्तवनचारिणे वचो नखरिणे वादिराजकेसरिणे नमः कामधेनुर्यथा पूर्वं सर्वाभीष्टफलप्रदा तथा कलौ वादिराजश्रीपादोऽभीष्टदः सताम् तपो विद्याविरक्त्यादिसद्गुणौघाकरानहं वादिराजगुरून् वन्दे हयग्रीवदयाश्रयान् हयग्रीवपदाम्भोजलोलभृङ्गं सतां गुरुं नमामि श्रीवादिराजं ज्ञानवैराग्यसम्पदं कुष्ठापस्मारलूतान्तान् बालस्फोटादिकान् बहून् मृत्तिकानाशयत्येव वृन्दावनगता मुनेः वादिराजगुरोः पादसलिलस्य च पानतः अपमृत्युं जयत्याशु तथा सौख्यमवाप्नुयात् इति श्रीवादिराजकवचं सम्पूर्णं श्रीवादिराजगुरुवन्तर्गत श्रीकृष्णार्पणमस्तु।